ओम नमो भगवते वासुदेवाय नमः। प्रिय भक्तों, विष्णु सहस्त्रनाम भगवान नारायण के 1000 नामों की वह श्रृंखला है जिसे जपने मात्र से मानव के समस्त दुख और कष्ट दूर हो जाते हैं और भगवान विष्णु की अगाध कृपा प्राप्त होती है। भक्तों, विष्णु सहस्त्रनाम का जाप करने में कोई ज़्यादा नियम और विधि नहीं है, परंतु मन में श्रद्धा और विश्वास अगर हो तो भगवान की पूजा करने का एक विधान है कि आपके पास पूजन की सामग्री हो या ना हो, पर मन में अपने इष्ट के प्रति अगाध विश्वास और श्रद्धा अवश्य होनी चाहिए। और ठीक उसी प्रकार विष्णु सहस्त्रनाम का पाठ करते समय आपके हृदय में भगवान श्री विष्णु अर्थात नारायण के प्रति पूर्ण प्रेम, श्रद्धा, विश्वास और समर्पण का भाव होना अति आवश्यक है। और जिस प्रकार की मनोस्थिति में होकर आप श्री विष्णु सहस्त्रनाम का पाठ करते हैं, उसी मनोस्थिति में भगवान विष्णु आपकी पूजा को स्वीकार करते हैं और आपके ऊपर अपनी कृपा प्रदान करते हैं। और भगवान के 1000 नामों के स्मरण मात्र से मनुष्य के पाप कष्ट दूर हो जाते हैं। जो भी प्राणी भगवान विष्णु के 1000 नामों का स्मरण करता है, उसकी आयु, विद्या, यश, बल बढ़ने के साथ साथ वह संपन्नता, सफलता और सौभाग्य प्राप्त करता है और उसकी समस्त मनोकामनाएं पूर्ण होती है और वह दैवी सुख, ऐश्वर्य, संपदा के साथ संपन्नता का स्वामी बनता है और अपने भगवान की अपार मनोकामना प्राप्त करता है। श्री विष्णु सहस्रनाम स्तोत्रम। ओम विश्वं विष्णुं वषट्कारो भूतभव्य भवत्प्रभु भूतकृत भूतभृतभावो भूतात्मा भूतभावना भूतात्मा परमात्मा च मुक्तानां परमं गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञो अक्षर एव च योगो योगविदां नेता प्रधान पुरुषेश्वरः नारसिंहवपु श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवस्थाणु भूतादिनिधि अव्ययः शंभो भावनो भर्ता प्रभवः प्रभु ईश्वरः स्वयंभूः शंभु आदित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो अमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्तविष्ठः स्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्ष प्रतर्दनः प्रभूतः त्रिककुब्धामं पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृति आत्मवान् सुरेशः शरणं शर्मः विश्वरेताः प्रजाभवः अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धि सर्वादिः अच्युतः वृषा कपिः अमेयात्मा सर्वयोगविनिश्रितः वसुः वसुमनाः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुः विश्वयोनिः शुचिस्रवाः अमृतः शाश्वतः स्थाणुः वरारोहो महातपाः सर्वगः सर्वविद्भानुः विश्वकः सेनो जनार्दनः वेदो वेदविद् अव्यङ्गो वेदाङ्गो वेदवित् कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दृष्टः चतुर्भुजः भ्राजिष्णुभोजनं भोक्ता सहिष्णु जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशो अमोघः शुचि ऊर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः वैद्यो वेद्य सदा योगी वीरः माधवो मधुः अति इंद्रियो महामायो महोत्साहो महाबलः
महाबुद्धिः महावीर्यो महाशक्तिः महाद्युतिः अनिर्देश्यो वपुः श्रीमान् अमेयात्मा महादिदृक् महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिः मद्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुः गुरुतमो धामः सत्यः सत्यपराक्रमः निमिषो अनिमिषी सृग्वी वाचस्पति उदारधीः अग्रणीः ग्रामणीः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः संवर्तको वह्नि अनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृग् विश्वभुग् विभुः सत्कर्ता सत्कृतः साधु जहु नारायणो नरः असंख्येयो अप्रमेयात्मा विशिष्टशिष्टकृत् शुचिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णुः वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टप्रकाशनः ओजः तेजो द्युतिधरः प्रकाश आत्मा प्रतापनः हृदस्पष्टाक्षरो मन्त्रः चन्द्रांशुः भास्करद्युतिः अमृतांशोद्भवो भानुः शशबिन्दुसुरेश्वरः औषधं जगतः सेतुः सत्यधर्मः पराक्रमः भूतभव्यभवन्नाथः पवनः पावनो अनलः कामः कामकृतकान्तः कामः कामप्रदः प्रभुः युगादिकृतयुगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजित् अनन्तजित् इष्टो विशिष्ट शिष्टेष्ट शिखण्डी नहुसो वृषः क्रोधः क्रोधकृतकर्ता विश्वबाहु महीधरः अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुः आदिदेवः पुरन्दरः अशोकः तारणः तारः शूरः शौरिः जनीश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभो अरविन्दाक्ष पद्मगर्भः शरीरभृत् महर्धिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलभः सर्वो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः भिक्षरो रोहितो मार्गो हेतुः दामोदरः सः महीधरो महाभागो वेगवान् अमिताशनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः पररद्धि परमस्पष्ट तुष्टपुष्ट शुभेच्छणः रामो विरामो विरजो मार्गो नेयो नयो अनयः वीरः शक्तिमतां श्रेष्ठ धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थाविरः स्थाणु प्रमाणं बीजमव्ययम् अर्थो अनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णः स्तविष्टो अभूर्धर्मयूपो महामखः नक्षत्रनेमि नक्षत्री क्षमा क्षामा शमीहनः यज्ञो महेज्यश्च क्रतुः शत्रं शतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रतः सुमुखः सूक्ष्म सुघोषः सुखदः सुहृत्
मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्धर्मकृतधर्मी शतशतक्षर अक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमि सत्त्वस्थ सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो मृतपः सोमः पुरुजित्पुरुषोत्तमः विनयो जय सत्यसन्धो दासार्ह सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महारः स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदश्रीदशाध्यक्षो महाशृङ्गः कृतान्तकृत महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदाः स्वाङ्गो जितः कृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुगतिसत्तमः सुधन्वाखण्डपरशुर्दारुणो द्रविणप्रदः दिविस्पृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिशामा शामगः शाम निर्वाणं भेषजं भिषक् संन्यासकृच्छ्रमः शान्तो निष्ठा शान्तिः परायणं शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ते निवृत्तात्मा संक्षेप्ता क्षेमकृत् शिवः श्रीवत्सवक्ष्याः श्रीवासः श्रीपति श्रीमतां वरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधि श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षः स्वङ्गसदानन्दो नन्दिर्ज्योतिगणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्नसंशयः उदीर्णः सर्वतः चक्षुरनीशः शाश्वतस्थिरः भूयशो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मान् अर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो अप्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमिनिहावीरः शूरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देश्य वपुः विष्णु वीरो अनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृतब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यः स्तवप्रियः स्तोत्रं स्तुतिः स्तोतारणप्रियः पूर्णः पूरिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूता वासो वासुदेवः सर्वासु निलयो अनलः दर्पः दर्पदो दृप्तो दुर्धरो अप्था पराजितः विश्वमूर्ति महामूर्तिः दीप्तमूर्तिः अमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः एको नैकः सवः कः किं यत्तत्पदमनुत्तमं लोकबन्धो लोकनाथो माधवो भक्तवत्सलः सुवर्णो वर्णो हेमाङ्गो वराङ्गः चन्दनाङ्गदी वीरः विषमः शून्यो धृता शिरचलश्चलः अमानी मानदो मान्यो लोकस्वामीति लोकधृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषोद्युतिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः
चतुर्मूर्तिः चतुर्बाहुः चतुर्व्यूहः चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेदविदेकपात् समावर्तो अनिवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः शुभांगो लोकसारंगः सुतंतुस्तंतुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भव सुंदर सुंदो रत्नलाभ सुलोचनः अर्को वाजसनः श्रृंगी जयंत सर्वविजयी सुवर्णबिंदुरक्षोभ्य सर्ववागीश्वरेश्वरः महाहृदो महागरतो महाभूतो महानिधः कुमुदः कुंदरः कुंदः पर्जन्य पावनो अनिलः अमृतांशो अमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभ शुभ्रत सिद्ध शत्रुजिच्छत्रुतापनः न्यग्रोधो औदुम्बरो अश्वत्थः चाणूरार्धनिषूदनः सहस्रार्ची सप्तजिह्व सप्तधाः सप्तवाहनः अमूर्तिरनघो अचिन्त्यो भयत्कृत भयनाशनः अणुः बृहत्कृशः स्थूलो गुणभिन्निर्गुणो महान् अधृतः स्वधृतः श्वास्य प्राग्वंशो वंशवर्धनः भारभृतकथितो योगी योगीश सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रियाः प्रियार्हो अर्ह प्रियकृत्प्रीतिवर्धनः विहाय गतिर्ज्योतिर्षुरुचिर्हुतभुग् विभुः रविर्विरोचनः सूर्यः सवितारविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः सनातसनातन्तमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत स्वस्ति स्वस्तिभुग् स्वस्ति दक्षिणः अरौद्रः कुण्डलीचक्रे विक्रम्योर्जितशासनः शब्दातिगः शब्दशः शिशिरः सर्वरीकरः अक्रूरः पीशलो दक्ष्यो दक्षिणक्षमिणाम्बरः विदत्तमो बीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपो अनन्तश्रीजितमन्यो भयापः चतुरस्रो गम्भीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजनमादिः भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः शतपथाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्राणभृत प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञकृत यज्ञी यज्ञभुग् यज्ञसाधनः यज्ञान्तकृत यज्ञगुह्य अन्नमन्नाद एव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देविकी नन्दनः स्रष्टा क्षितीश पापनाशनः शङ्खबृन्नन्दकी चक्री सारङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्य सर्वप्रहरणायुधः ॐ सर्वप्रहरणायुधः ॐ नम इति।